हरिः ओम् अम्बे अम्बिके मालिके नमानयति कश्चन सशस्त्य शवकाः सुभद्रिकाङ्गाम्बीलवासिनीम् दुर्गे स्मृता हरसिवेतिमशेषजन्तु स्वस्ते स्मृता मतिमतेव शुभान्दरासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता नेत्री दोनहिरे प्रकाशपसरे अत्यन्तते साजिरे माथा शेन्दुरपाधरे वरिवरे दुर्वाङ्कुरा चेतुरे माझे चित्तविरे मनोरथपुरे देखो निचिन्ता हरे गोसावे सुत वासुदेव कविरे त्यामोरयाला स्मरे गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले चरणकमलेभ्यो नमः। दिव्यचन्दनं समर्पयामि त्वाङ्गन्धर्वा अखनौ स्वामीन्द्रस्त्वां बृहस्पतिः त्वामोखदे सोमो राजाभ्युदवान्यक्षमादमुच्यत चन्दनं समर्पयामि चन्दनस्योपरि अक्षदाम् अक्षन्नमीमदन्दैशवप्रिया अधूखत अस्तोखत स्वभानवोऽप्यप्राणविष्ठयामते जोजान्विन्द्रते हरे चन्दनस्योपरि अक्षदान् समर्पयामि हरिद्रा कुङ्कुमाक्त सकल सौभाग्यमङ्गलद्रव्याणि समर्पयामि अहिरिव भोगैः पर्जेति बाहुञ्जाया हेतिं परिबाधमानः हस्तग्नोऽभ्यजवाब्बयूनानि विद्वान् पुमान् पुमाग्गुसंवरिपादपुष्पतः सकल सौभाग्यमङ्गलद्रव्याणि समर्पयामि ऋतुकालोद्भवपुष्पम् ओखदेः प्रतिमोदध्वं मुखपवतेः प्रसूवरेः अश्वा इव सजितवरेर्बेरुधः पारयिष्णवाः ऋतुकालोद्भवानि पुष्पाणि समर्पयामि सायंकाले नैवेद्यं निवेदयामि।